वैकुण्ठवर्धितबलोत भवत्प्रसादाद् अम्भोजयोनिरसृजत् किल जीवदेहान् स्तास्नूनि भूरुहमयानि तथातिरश्चां जातिर्मनुष्यनिवहान् अपि देवभेदान् मिथ्याग्रहास्मि मतिराकविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां ससृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणं विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीं तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यदो जनिमृढो भवदेकदेशः नामानि मे कुरु पदानि च हाविरिञ्चेति आदौ रुरोध किल तेन सरुद्रनामा एकादशाह्वयतया च विभिन्नरूपं रुद्रं विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरं तं रुद्राभिसृष्टभयदाकृति रुद्रसङ्कसम्पूर्यमाण भुवनत्रयभीतचेताः मा प्रजासृज तपश्चरमङ्गलायेति आचष्टतं कमलभूर्भवदीरितात्मा तस्यात सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरक्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षो श्रीनारदश्च भगवान् भवदङ्घ्रिदासः धर्मादिकान् अभिसृजन्नत कर्दमं च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहान् अपि सर्वविद्याः कुर्वन्निजाननगणा चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमत देहमजो विभज्य स्त्रीपुंसभावमभजन् मनुतत्त्वदुभ्यां ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्द मारुतपुरेश निरुन्धिरोगान् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।